एका कक्षा एतदर्थं समायोजिता अस्ति। अनुवाद समये अथवा भाषण समये ये मुख्याः बिन्दवः भवन्ति तान् प्रति अस्माकम् अवधानं स्यात्। के मुख्याः तत्र अंशाः भवन्ति तान् आधृत्य अत्र अस्यां कक्षायां किञ्चित् अस्माभिः चर्च्यते। विभक्त कारक विभक्तयः भवन्ति अथ च उपपद विभक्तयः भवन्ति। कारक विभक्तीनां विषये सामान्य चर्चा अस्माभिः गतसत्रे इत्युक्ते ह्यः कृता। अद्य कारक प्रकरणे यानि वार्तिकानि आगतानि सन्ति, सुप्रसिद्धानि वार्तिकानि, अथ च अन्ये ये नियमाः सन्ति तेषां विषये वयम् अद्य अस्मिन् सत्रे चर्चामः। कानिचन वाक्यानि मया अत्र लिखितानि सन्ति। तानि वाक्यानि भवन्तः किं कुर्वन्ति, अवलोकयन्ति, सम्यक्तया पश्यन्ति, दृष्ट्वा निर्धारयन्ति यद् इदं वाक्यं शुद्धम् अस्ति वा अशुद्धम् इत्यस्मिन् विषये भवन्तः विचाराधीनाः भविष्यन्ति, विचारान् करिष्यन्ति। अस्तु, अत्र वाक्यानि अहं दर्शयामि, भवन्तः पठन्ति, पठित्वा यद् उत्तरम् अस्ति भवन्तः यच्छन्ति। अस्तु, पुनः ये न वदन्ति आधिक्येन तैः किञ्चित् वक्तव्यम्, अन्यथा ये सर्वदा भाषमाणाः भवन्ति ते तु जानन्ति एव। भवत्सु केचन अत्युत्तमाः सन्ति, ते एतादृशान् विषयान् जानन्ति, अतः ये न वदन्ति अथवा सकृदपि न अभाषन्त तादृशाः वदन्तु कृपया। दृश्यते वा? पठन्तु। किमस्ति? विश्वविद्यालय के चारों ओर मार्ग हैं। कः वदति? भवान् वदतु। मार्गाः सन्ति। विश्वविद्यालयं परितः मार्गाः सन्ति। मार्ग के लिए और कोई शब्द बोल सकते हैं? अद्वाह, अध्वन शब्द, तो क्या बनेगा? अध्वानः। और कोई शब्द हो सकता है? पंथानः। और कोई शब्द हो सकता है? न बहुवचने किं भविष्यति? वर्त्मनि वर्तमानि अनेन प्रकारेण भवन्ति। भवान् द्विवचनं वदति। अस्तु, एतदपि संज्ञाने अस्माकं स्यात्। सम्यक् अस्ति। प्रधानमंत्री के दोनों ओर सैनिक हैं। राजकिशोर झा महोदय वदति। अच्छा, पहले तो पूर्वम् एवं वदतु, अत्र कर्तृपदं किम् अस्ति? प्रधानमंत्री अस्ति वा कर्तृपदं? सैनिकाः। कर्तृपदं सैनिकाः। सम्यक्। वदतु, अनुवादं करोतु। रंजन होता वदतु। भवान् PhD करोति खलु? अस्तु। पुरतः प्रधानमन्त्रिणः उभयतः सैनिकाः सन्ति। अन्यः कश्चन वदति वा? भवान् मास्तु, भवती वदतु। भवन्ति, सैनिकाः भवन्ति। प्रधानमन्त्रिणं भारतदेशस्य एक एव प्रधानमन्त्री अस्ति, अतः तम् अभितः अथवा परितः न, उभयतः सैनिकाः भवन्ति। किमर्थं भवन्ति? रक्षणार्थं, रक्षायै। अस्तु,
विराजन्ताम कृपया। संति अपि भवितुं भवन्ति इत्युक्ते होते हैं। हाँ, राष्ट्रद्रोही लोगों को धिक्कार है। बोलिए, भवान वदतु महोदय कृपया, भवान वदतु। हाँ, हाँ? हाँ, वदतु भवान यथा अवगच्छति। भवान वदतु। राष्ट्रद्रोही जनां धिक् अस्तु। हाँ, भवान वदतु कृपया। भवान महोदय, ज्ञान सिंधु महोदय से पृष्ठे अस्ति। हाँ, भवान एव। हाँ, राष्ट्रद्रोही धिक् अस्ति। भवान उत्तिष्ठतु, भवान वदतु। राष्ट्रद्रोही जनान् धिक्। इदं शुद्धम् अस्ति वा? भवितुमर्हति? हाँ? देखो, हिंदी भाषा की प्रकृति और संस्कृत भाषा की प्रकृति में थोड़ा अंतर है। आप लोगों को मत ग्रहण करिए। आप राष्ट्रद्रोही कोई शेर नहीं होगा, कोई गधा नहीं होगा, कोई घोड़ा नहीं होगा। राष्ट्रद्रोही कौन होगा? कोई ना कोई व्यक्ति ही होगा, मनुष्य ही होगा। इसलिए क्या बोलना चाहिए उसमें? हाँ, धिक् राष्ट्रद्रोहिणः, धिक् राष्ट्रद्रोहिणः, राष्ट्रद्रोही, राष्ट्रद्रोहिणौ, राष्ट्रद्रोहिणः, द्वितीयायां राष्ट्रद्रोहिणं, राष्ट्रद्रोहिणौ, राष्ट्रद्रोहिणः। साक्षात् वदन्तु राष्ट्रद्रोहिणः धिक्। द्वितीया विभक्तिम् आश्रित्य अत्र, इत्युक्ते धिक् पदम् आश्रित्य का विभक्ति अस्ति? द्वितीया विभक्ति अस्ति, उपपद विभक्ति अस्ति। धिक् ने धिक्कार तो इसमें लिखा है हमने, धिक्कारः, धिक्कारं करोति भवितुमर्हति, किन्तु मया न दृष्टं। किन्तु धिक् इति पदम् अस्ति, धिक् योगे द्वितीया अस्ति। अस्तु। भक्ति के पास शक्ति ठहरती है। भक्ति के पास शक्ति ठहरती है। नए नए वाक्य मिल रहे हैं ना आपको, ऐसा कोई रेडीमेड नहीं ना इसमें कोई। हाँ, बोलिए। हाँ, बहुत ही वदतु प्रांजल। शक्तिम वसति, शक्ति ही वसति। अच्छा, और क्या हो सकता है? तिष्ठति और भवति इति भवितुमर्हति। अस्तु। किमस्ति? भक्तिम निकषा, भक्तिम निकषा शक्ति ही भवति। अस्तु। राष्ट्रपति के पास देश की जगह का मानिए, देश का सबसे बड़ा सुरक्षा चक्र है। की इति निष्कासयतु का। हाँ, हाँ, भवान वदतु, उत्तिष्ठतु। हाँ, शीघ्रं, समय नास्ति अस्माकं समीपे। बृहत् सुरक्षा चक्रम अस्ति। अन्यत् भवितुमर्हति वा किमपि? बृहत् तमम् चक्रम पदम वस्तुतः नपुंसी प्रयुज्यते। बृहत् तमम् सुरक्षा चक्रम अस्ति। किमस्ति? राष्ट्रपतिं निकषा समय, राष्ट्रपति समय अथवा निकषा। हाँ, अग्रे किमस्ति? जल महल के ना भविष्य, षष्ठी भविष्य, उपपद विभक्ति आश्रित तदई भविष्य। हाँ, जल महल के सभी ओर, सभी ओर का अर्थ निकालिए, सर्व, चारों ओर। हाँ, हाँ, बताइए। जल महल, जल महलम, जल भवनम,
अच्छा पहले तो ये बताइए जल महल कहाँ पर है? जयपुर एव अस्ति, जयपुर एव अस्ति। हाँ कः वदति? भवान् वदतु, भवान् उत्तिष्ठतु। हाँ वदतु, शीघ्रं वदतु, समयः नास्ति, अस्माकं समयः अत्यन्तम् अल्पीयान् अस्ति, अल्पीयसि समये सर्वं साधनीयमस्ति। हाँ न, पानी बह रहा है, जलं प्रवहति। अन्यत् किं? महल् इत्यस्य कृते किमपि पदं? प्रासादं, जलप्रासादं सर्वतः किम? जलम प्रवहति। जल के लिए और अन्य पद कौन कौन से हो सकते हैं? अस्तु, संस्कृत के बिना संस्कृति संरक्षण असंभव है। संस्कृतम बिना संस्कृति संरक्षणम असंभवम अस्ति, ऐसा। साक्षात तिगंत पद का प्रयोग करिए, असंभव, ये हिंदी का अनुकरण मत करिए। असंभवती ना संभवती, अनेन प्रकार शक्य। अस्तु, हाँ, विद्यार्थी विद्यालय की ओर न जाकर उद्यान में बैठ गए। हाँ, भवतः समीपे या अस्ति, भवन्तं निकषा यः जना यः विद्यार्थी अस्ति सः वदेत्। भवान् वदतु कृपया। कर्तृपदं किमस्ति? विद्यार्थी। तर्हि अत्र योजयतु। शीघ्रं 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 कर्तव्यमस्ति। अस्तु, भवान् वदतु। हाँ वदतु, शीघ्रं वदतु। हाँ, विद्यालयं प्रति गत्वा न गत्वा, हाँ हाँ, उद्याने उपविशन्ति। अस्तु, अन्यः कश्चन करोति वा किञ्चित् परिष्कारं? भवान् वदतु। अस्तु, हरि ओम्, एनं श्रोण्वन्तु कृपया। विद्यार्थिनः विद्यालयं प्रति न गत्वा उद्याने अतिष्ठन्। उद्याने अतिष्ठन्। स्था धातु का अर्थ क्या है? स्था गति निवृत्तौ। हाँ? अन्यापि क्रियापद, अन्यत् क्रियापदं भवितुमर्हति वा? उपाविशन्, अन्यत् उपाविशन्। अस्तु, अस्तु। अच्छा, न गत्वा की जगह कुछ और हो सकता है क्या? अगत्वा, ये प्रयोग करना चाहिए। अकृत्वा अगत्वा अनेन प्रकारेण वयं यदि कुर्मः तदानीमेव वाक्यं विशुद्धं भवति। अस्तु, साधु। हाँ, भूखे व्यक्ति को कुछ भी अच्छा नहीं लगता है, ये तो बता सकते हैं आप फटाफट से। हाँ, वदन्तु वदन्तु। अस्तु, भवती वदतु। हाँ, बुभुक्षितं न प्रतिभाति किंचित। अच्छा, बुभुक्षितं किमर्थम् अस्ति अत्र? प्रति प्रतिभाति अस्ति। अस्तु, अत्र महान विचार, अतः इदं पदम इदं वाक्यं स्थापितम् अस्ति। सनातन विरोधी को धिक्कार है। दोबारा से धिक्कार आया है, लेकिन धिक् का प्रयोग यहाँ नहीं करना है। हाँ बोलिए, कौन बोले? हाँ, बहुत बहुत ही मस्त। ये इनका क्या नाम है भगिनी का? शालिनी भगिनी उत्तिष्ठ। हाँ हाँ, सनातन विरोधिनः, विरोधिनम, साधु साधु। हाँ, वदन्तु, भवान् वदतु। शुद्धमस्ति अशुद्धमस्ति?
हाँ, माम अभितः मित्रे स्तः साधु अस्ति भवान्। हाँ, अस्तु। अग्रे वदन्तु। तेषां परितः जनाः परिभ्रमन्ति, किं भविष्यति वदन्तु, सह मिलित्वा वक्तुं शक्नुवन्ति। तान् परितः जनाः परिभ्रमन्ति। अस्तु, अत्र किमस्ति, भवती उत्तिष्ठतु पुनः। एतस्य किमस्ति, लङ्गि परिवर्तनं करोतु। तान् परितः जनाः परिभ्रमन्ति, एतस्य वाक्यस्य लङ्गि परिवर्तनं करोतु। लङ्गि इत्युक्ते लङ् लकारे। हाँ, भवती न जानाति, भवती कर्तुं शक्नोति। उत्तिष्ठतु, वदतु, प्रयतताम्। हाँ, भवान् कर्तुं शक्नोति, उत्तिष्ठतु। हाँ, भवती कर्तुं शक्नोति, करोतु। हाँ, अस्तु, भवती करोतु। हाँ, हाँ, भवती वदतु। एक कालांश जो है ना, हमको उपसर्ग सहित धातुओं का भी रखना पड़ेगा, है ना। पश्यन्ति महोदय, किम अस्ति अपरिभ्रमन् कः वदति, भवान् उत्तिष्ठतु, वदतु। हाँ, अब इसमें जो है ना, अब तुमने जो बोला है ना, इस पर बहुत लंबा चौड़ा व्याख्यान हो सकता है ना। पहले तो क्या बोलते हैं कि पहला मैंने ऐसा व्यक्ति मतलब देखा जो उपसर्ग के आगे लगा रहा है, मतलब और भी देखे हैं, लेकिन कार्यशालायां भवान अस्ति तथा भवान एवं वदति। भवान वदतु। भवान भवतः एतस्य मित्रं भवान। हाँ हाँ, वदतु वदतु। पर्यभ्रमन्, परि अभ्रमन्, तर्हि अत्र किं भविष्यति, पर्यभ्रमन्। उपविशन्तु, कृपया एतस्मिन् विषये ध्यानं यच्छन्तु। हाँ, सूरदां निकषा आत्मीयाः भवन्ति। शीघ्रं शीघ्रं। सूरदां निकषा आत्मीयाः भवन्ति। हाँ, वदतु प्राञ्जल। अस्तु, एतस्य भवान् परिवर्तनं करोतु तत्र भावे। हाँ, वाच्य परिवर्तनं करोतु। हाँ, भवान् मा वदतु, स प्रयासं करोति। हाँ, कुत्र भूयते। सम्यक्। आत्मीयैः सूरदः निकषा भूयते। सम्यक् अस्ति। हाँ, युवयोः समया बालाः क्रीडन्ति। कियन्ति सरलानि वाक्यानि सन्ति। भवन्तः पश्यन्तु, भवन्तः अत्र चिन्तामग्नाः भवन्ति। वदतु मोनु, वदतु। केवलं लिखामि, पहले ही हथियार डाल दिए सब। हाँ, वदति। हाँ हाँ, वदतु, भवान् वदतु। न, भवतः पृष्ठे अस्ति। हाँ, भवान् वदतु। समया योगे का विभक्ति भवति, द्वितीया भवति, भवन्तः जानन्ति एव। हाँ, तर्हि युवयोः इत्यत्र का विभक्ति अस्ति, षष्ठी विभक्ति द्विवचनम् अस्ति, सप्तमी विभक्ति द्विवचनमपि अस्ति, प्रातिपदिकं किमस्ति, युष्मत् शब्दः अस्ति। तर्हि द्वितीया का भविष्यति युवयोः इत्यस्य,
युवां समय तर्हि बालाः क्रीडन्ति। परिवर्तनं कर्तुं शक्नोति वा? करोतु। कृपया शीघ्रं करोतु, समयः नास्ति। वदतु। के कर्तुं शक्नुवन्ति एतस्य प्रयासम्? अस्तु, कः करोति? कः प्रयतिष्यते? भवान् वदतु। क्रीड्यते। अस्तु, एवं वदतु। क्रीड् यः धातुः अस्ति सः कीदृशः अस्ति? सकर्मकः अकर्मकः? अकर्मकः। साधु। वदन्तु, भवान् वदतु। विदेशं प्रति नेतारः यान्ति। अस्तु, भवान् उत्तिष्ठतु। परिवर्तनं करोतु। कर्म कुत्र अस्ति अत्र? तदैव कर्तव्यमस्ति। विदेशं प्रति नेतारः यान्ति। परिवर्तनं करोतु। वाच्य परिवर्तनं करोतु। नेतृभिः विदेशं प्रति यान्ति इति लिखितमस्ति खलु? कथं भविष्यति? भवान् पूर्वम् अत्र धातुः कः अस्ति? पूर्वं वदतु। गम्यते भवितुं शक्यते। कथं भविष्यति? धातुः एव पृथक् अस्ति। केन वक्तुं शक्यते? अस्तु, उपविशतु, भवान् उपविशतु। अत्र यान्ति इति अस्ति। या प्रापणे धातुः अस्ति तदानीं तत्र परिवर्तनं भवति यायते। किं परिवर्तनं भवति? भवान् धातुमेव परिवर्तयति। धातु परिवर्तनं मास्तु। यः धातुः अस्ति तत्रैव परिवर्तनम् अपेक्षते। तर्हि किं भविष्यति? यायते। यायते इति अस्ति। किं वक्तुम् इच्छति? नेतारः नेतृभिः अस्ति खलु? बहुवचनं तु अत्र अस्ति। नेतृभिः किं क्रियते? यायते। स्पष्टम्? अवगतं वा? दुष्टेभ्यो अस्तु, शीघ्रं कुर्मः। अत्र एतावन्ति वाक्यानि अस्माभिः दृष्टानि सन्ति। तत्र नियमवार्तिकमस्ति। अभितः परितः समया निकषा प्रतियोगे अपि इत्युक्ते एतेषां योगे अपि का विभक्ति भवति? द्वितीया भवति। तत्र एकं सूत्रमस्ति उपान वद्यांग बस, तत्रैव अस्ति कदाचित्। अतः वार्तिककारः वार्तिककारेण इदं वार्तिकं लिखितम्। गांव के दोनों ओर नदी है। शीघ्रं शीघ्रं वदन्तु। ग्रामम। ग्रामम। अब अभिता की जगह बोल दीजिए उभयतः। अस्तु, एकम इतोपि अस्ति। अग्रे विश्वविद्यालय के चारों ओर वृक्ष। विसर्ग हटा दीजिएगा, हिंदी का वाक्य है। विश्वविद्यालयम सर्वतः उभ सर्वतः सो कार्य। कर्महीन लोगों को धिक्कार है। कर्महीनान अथवा अकर्मण्यान। पठन्तु एकवारम्। उभ सर्वतः सो कार्य धिगुपर्याविषुत्रिषु द्वितीयां त्रेडितान्तेषु ततो अन्यत्रापि दृश्यते। मिलित्वा एकवारं पठन्तु। उभयतः सर्वतः धिक् एतेषु योगे का विभक्ति भवति? द्वितीया भवति। किन्तु तस्य परमां निर्णीतम् एकं सूत्रमस्ति। तत्रापि द्वित्वस्य काचित् व्यवस्था अस्ति। अतः
उपरि उपरि, अधो अध, अद्य अधि एतेषां योगे अपि द्वितीया विभक्तेः प्रयोगः भवति। विष्णु इस लोक के ऊपर ऊपर हैं, तत् रूपम भवितुमर्हति। कथम विष्णुम विष्णुः लोकम उपरि उपरि अस्ति। भगवान पृथ्वी पर कहीं पास ही हैं, तो अद्य अधि का प्रयोग कर सकते हैं। अधि अधि तो क्या बोलेंगे? ईश्वरः पृथ्वीम अद्य अधि अस्ति अथवा वर्तते। नारायण पाताल लोक के नीचे हैं, सुवेदी नहीं, भगवान नारायण, है ना। तर्हि किमस्ति? नारायण वदतु, नारायणे वक्ष्यति इदं वाक्यम्। नारायणः। अत्र एकं सूत्रम् अस्ति, तत्र उपर्यध्य धसः सामीप्ये, समीपता योगे एतद् किमस्ति? अत्र का संज्ञा भवति? आम्रेडित संज्ञा इति अस्ति। अस्तु। अर्चक भक्त को देवी के दर्शन करवाता है, बताइए। प्रयासं कुर्वन्तु, अग्रे तु अस्ति नियमाः सन्ति, तान् नियमान् आधृत्य, व्याकरण नियमान् आधृत्य वाक्यानि रचितानि सन्ति। स्पष्टं? यदि किमपि भवन्तः तत्र अशुद्धिं पश्यन्ति चेत् वक्तुम् अर्हन्ति, महोदय अत्र अशुद्धिः अस्ति, कृपया संशोधयतु, परिष्करोतु इति भवद्भिः अपि वक्तुं शक्यते। सूत्रम् अस्ति, व्याकरणे एव अस्ति। तत्र लिखितमस्ति, विवरणे लिखितमस्ति, तत्र लब्धुं शक्यते। मूले सूत्रं तु तत्रैव भवति। मूलेषु इत्युक्ते क्वचित् अष्टाध्याय्यामेव स्यात्। अब इदानीं तद् न स्मरामि कस्मिन् अध्याये अस्ति। अर्चकः, अर्चक भक्त को देवी के दर्शन करवाता है। बोलिए शीघ्रम। कर्तृपदं किमस्ति? अर्चक। एतद् ण्यन्तावस्थाया वाक्यं वा अण्यन्तावस्थाया? ण्यन्तावस्थाया वाक्यमस्ति। तर्हि कथं भविष्यति? अर्चकः भक्तं, अत्र गड़बड़ अस्ति, हिंदी के हिसाब से बोलेंगे तो गड़बड़ है। सम्यक् वदति। देवीं किं करोति? दर्शयते। आत्मनेपद में होगा, क्या होगा? दर्शयते। तृतीया अपि भवति तत्र। एवमेव अभिवादयते इत्यादि भवति। पिता पुत्रम अध्यापकम अभिवादयते अथवा पुत्रेण, एतदपि भवितुम् अर्हति। अत्र एकं वार्तिकम् अस्ति, अभिवादी दृशोर आत्मने पदे वेति वाच्यम्। आत्मने पदे अभिवादयते, दर्शयते इत्येव भवति। स्पष्टम्? अवगतं वा? इदं वार्तिकम् अत्र किं कार्यं करोति? अस्तु। स्वामी सेवक से लोगों को खाना खिलवाता है। ये ज्ञान सिंधु बताएंगे इसको। स्वामी सेवकैः जनान् भक्षयति, भक्षयति अथवा भोजयति प्रयोगे तो स्वामी सेवकं भोजयति। तर्हि तादृशः प्रयोगः न कर्तव्यः। तर्हि आदि खाद्योर्न इति एकं वार्तिकम् अस्ति। तर्हि आदयति खादयति एतदपि भवितुम् अर्हति। आदि खाद्योर्न, तर्हि तत्र कर्म संज्ञा न भविष्यति, तर्हि तृतीया भविष्यति। अतः किं भविष्यति? स्वामी सेवकैः जनान् किमस्ति? खादयति, है ना। किं खादयति? भोजनम खादयति, है ना। लोगों को नहीं खिलवाते, भोजन को खिलवाते। अयम अर्थ। भक्षेर अहिंसार्थस्य न। यदि क्या, कौन सा अर्थ है? नारायण भवान एतद् वार्तिकं स्पष्टीकरोतु। भक्षेर अहिंसार्थस्य न, इदं वार्तिकं किं कथयति? निषेधकं वार्तिकम्।
भक्षे अहिंसार्थस्य न अहिंसार्थस्य भक्षे यदि हिंसा अर्थ अस्ति तर्हि का विभक्ति? हिंसार्थ अस्ति तर्हि तु तृतीया एव तृतीया भवति। और तत्र हिंसा अर्थ नास्ति तर्हि तृतीया भविष्यति। अस्तु साधु। इदम् अत्र वार्तिकद्वयम् अस्ति। किम् आदि खाद्योर्न भक्षेर अहिंसार्थस्य। अग्रे किम अस्ति? अध्यापक शिष्य से धर्म कहलवाता है। बहुत सोच समझ करके बोलिए, सब जगह नियम है। हाँ हाँ भगवान वदतु, बोलिए। हो गई ना सलाह, आप बोलिए। वदतु। अध्यापकः शिष्यं धर्मं भाषते भाषते। अत्र भवान् क्रियापदं पठतु। ब्रूते न न ब्रूते कथं भविष्यति? अत्र ण्यन्तावस्थायाम् अस्ति भो। ब्रू का कैसे होगा बताइए, क्या कहलाते हैं? कहता नहीं है, कहलवाता है। तर्हि का अवस्था अस्ति? ण्यन्तावस्था अस्ति। तर्हि किं रूपं भवितुं शक्नोति? भवान् वदतु। हाँ शिष्यैः धर्मान् वाचयति। हाँ अत्र अन्यः किम् अन्यः कश्चन वक्तुं कामयते वा? हाँ प्राञ्जल वदतु। भाषयति। हाँ साधु पुरुष भाषयति। भाषते इति अन्यन्तावस्था, भाषयति इत्युक्ते ण्यन्तावस्था। अस्तु। अत्र किम् अस्ति नियमः? जल्पति प्रभृतीनाम् उपसंख्यानम् एकं वार्तिकम् अस्ति। तर्हि अत्र अध्यापकः शिष्यं धर्मं भाषयति अथवा जल्पयति। जल्पति पृथक् अस्ति, जल्पयति इत्येव अस्ति। अस्तु। बालकस्य साकं माता भोजनं कृतवती। अत्र भवन्तः जानन्ति एव किं भविष्यति? बालकेन साकम्। अस्तु। अग्रे किम् अस्ति? सूरदां सार्धं। तर्हि अत्र किं भविष्यति? सूरदाम् अस्ति, अशुद्धम् अस्ति, तर्हि तृतीय विभक्ति बहुवचनं किम् अस्ति? हाँ पहले तो सूरज शब्द कैसा है बताइए। हाँ तकारांत है दकारांत है? हाँ कौन तकारांत के पक्ष में और कौन दकारांत के पक्ष में है? तकारांत के पक्ष में है। और दकारांत वाले हाथ खड़ा करो। हाँ तकारांत अस्ति दकारांत अस्ति? महोदय वदतु, भवान् वदतु। तकारांत शब्द, तकारांत पदम अस्ति दकारांत पदम अस्ति। कैसे हम जानेंगे कैसा पद है ये? सामान्य रूप से अगर जानना है तो इसलिए क्या है कि प्रथमा विभक्ति का बहुवचन देखिए हलंत शब्दों में। ठीक है, तो क्या हो जाएगा? ये शब्द दकारांत शब्द है। प्रथमा विभक्ति बहुवचने किम रूपम भवति? सूरदः न तो सूरतः। ठीक है, सुहृत् प्रथमा विभक्तौ भवति। तत्र नियमः अस्ति, संधि सूत्रम् अस्ति। तर्हि किमस्ति? सूरदाम् इति अस्ति। तो तृतीय विभक्ति बहुवचने किम अस्ति रूपम? सूरद्भिः सार्धम अहम विदेशम गतवान। अस्तु। कौन परिवर्तन करेगा? वाच्य परिवर्तन करिए इसका। वाच्य परिवर्तनम कुर्वन्तु। हाँ भवती वदतु। उत्थाय वदतु। उत्थाय। सम्यक् अस्ति वा? भवान् वदतु। वयं वाच्य परिवर्तनं न जानीमहे। पश्यन्तु, अहं मम तृतीया कक्षा अस्ति एषा। तृतीयायां कक्षायाम् अपि अहं मम अयमेव अनुभवः अस्ति। वाच्य परिवर्तने अस्माकं महत् कष्टमस्ति। शब्द रूपाणि न स्मर्यन्ते, धातु रूपाणि न स्मर्यन्ते, लकाराः न स्मर्यन्ते।
वदतु भवान् वदतु। पुत्रैः सार्धं मया विदेशागतः। विदेशागता, विदेशः, विदेशः गता, अत्र तिगन्त प्रयोगं करोतु। अगम्यत। अगम्यत किं भविष्यति? अगम्यत। अस्तु, भवती उत्तिष्ठतु। किं नाम अस्ति? विभा। हाँ, ऋत्विजां सह शिष्याः यजन्ते। पूर्वं वदतु। ऋत्विजाम् इत्यत्र का विभक्ति? तृतीया अस्ति। नहीं, इदानीम् अत्र ऋत्विजाम् इत्यत्र तृतीया विभक्ति अस्ति। हाँ, किं प्रातिपदिकं किमस्ति अत्र? ऋत्विक् प्रातिपदिकमस्ति वा? किमस्ति प्रातिपदिकं? ऋत्विज् जकारान्त पदमस्ति। कीदृशं पदमस्ति? जकारान्त पदमस्ति। तत्र प्रक्रिया आदि भवति, अतः ऋत्विग् इति प्रथमा विभक्तौ भवति। ऋत्विजाम् इत्यत्र का अस्ति? षष्ठी बहुवचनं। तर्हि अत्र का भविष्यति? सह योगे का विभक्ति भवति? हाँ, द्वितीया, तृतीया। तर्हि का भवति? वदतु। हाँ, वदतु। हाँ, किं भविष्यति वदन्तु। हाँ, ऋत्विग्भिः किं पदं भविष्यति? ऋत्विग्भिः सह शिष्याः यजन्ते। यजन्ते इत्युक्ते यागं कुर्वन्ति। सत्यनिष्ठ मनुष्य के साथ सर्वदा भगवान होते हैं। उपविशतु भवती। पीछे भवान् वदतु। भवतां पृष्ठे। हाँ, सत्यनिष्ठ मनुष्य से सर्वदा ईश्वर। पृथक् पृथक् कृत्वा वदतु पदानि। ये तो वाक्य मैं बना करके लेकर के आया हूं। देखिए आप, अगर आपसे बनाने के लिए कहे जाए तो फिर पूरा कालांश ही खाली चला जाएगा। वदंतु वदंतु, शीघ्रम वदंतु। सत्यनिष्ठ के साथ तृतीया लगाइए, क्या बनेगा? सत्यनिष्ठेन। मनुष्य के साथ भी तृतीया लगाइए, मनुष्येण। आगे सर्वदा। हाँ, सह, सह लगा दीजिए। सह सर्वदा कः भवति? ईश्वरः भवति, भगवान भवति। अस्तु, भवती पुनः अत्र परिवर्तनं करोतु। वाच्य परिवर्तनं। बैठो, वाच्य परिवर्तन करो, खड़े हो जाइए। हाँ, वाच्य परिवर्तन केवल किसका करना होता है? कर्तृपद और क्रियापद। बाकी तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी, इनमें कोई छेड़छाड़ नहीं करनी है। बहुत सरल, सबसे सरलम अस्ति वाच्य परिवर्तनम। हाँ, भवती करोतु। सा न करोति, भीति अस्ति तस्याम। हाँ, भवती करोतु। सत्यनिष्ठेन मनुष्येन सह अभवत्। होते हैं। भूयते, भूयते। हाँ, सम्यक्। द्वितीयादिषु विभक्ति परिवर्तनं भवति, किन्तु यत्र उपपदि विभक्त्या द्वितीया क्रियते तत्र कथं परिवर्तनं भविष्यति? सः इत्यत्रापि उपपद विभक्तिः अस्ति, द्वितीया यत्र क्रियते तत्रापि परिवर्तन। हाँ, युवां साकं युवां तत्र वस्तुतः किमस्ति? कर्म पद द्वितीया नास्ति, तत्र उपपद विभक्तिम् आश्रित्य अस्ति। अतः तत्र कदा परिवर्तनं नास्ति। एतदस्ति। संस्कृतज्ञों के साथ चर्चा सहज होती है। सुलभा भवती। हाँ, बनाइए, जल्दी जल्दी बनाइए, फटाफट। हाँ, वदतु प्राञ्जल। सहजा भवति, सत्यम। अन्यत् किमपि भवितुमर्हति वा?
अस्तु। भारत देश के साथ अमेरिका ने अनेक आर्थिक संबंध स्थापित किए। भारत देशेन साकं सार्धं समं तत्र कति पदानि भवितुमर्हन्ति? सार्धं समं साकं सह। किं सूत्रमस्ति? सह युक्ते अप्रधाने, सहार्थेन युक्ते अप्रधाने तृतीया स्यात्। भवन्तः जानन्ति एव। हाँ, एतद् वाक्यमस्ति। कः अत्र इदं वाक्यं निर्माति संस्कृतेन? भ्रष्ट अधिकारी को वे धन देते हैं। बहुत सोच समझ करके बोलना। हाँ, पूर्वं भवान् प्रयत्नं करोतु, अनन्तरम् अहं वदामि। हाँ, नहीं स्थापयत् नहीं, अस्थापयत्। हाँ, तदैव अस्ति। स्था धातु अस्ति, निजन्ते स्थापयति इति रूपं भवति। लङ्घि अस्थापयत्। हाँ, अब आर्थिक संबंधान नैकान् आर्थिक संबंधान अस्थापयत्, अनेन प्रकारेण भवितुमर्हति। हाँ, भ्रष्ट अधिकारी को वे धन देते हैं। बोलो नारायण, वदतु। हाँ, वदतु। धनम ददाति। देने के योग में कौन सी विभक्ति होती है? लेकिन क्या देने के योग में? दान देने के योग में होती है। किसके योग में होती है? दान दिया जा रहा है क्या? दान नहीं दिया जा रहा है। अस्ति अस्ति सत्यम अस्ति, होने के लिए तो बहुत कुछ है? ये अत्र एकं वार्तिकम् अस्ति। अहं चिन्तितवान् अस्मि, भवती न भवती भवन्तः अपि अत्र चिन्तनं कर्तुं शक्नुवन्ति। अत्र एकं वार्तिकम् अस्ति। अशिष्ट व्यवहारे दान प्रयोगे चतुर्थ्यर्थे तृतीया। धातु द्वयम् अस्ति। एकः धातु अस्ति दान दाने, एकः अस्ति दुदाय दाने। स्पष्टं? तर्हि तत्र भवति ददाति, अत्र भवति यच्छति। सूत्रमस्ति एकं पाघ्राद्मास्थाम्ना दान दृस् अर्ति सर्ति सद सदाम पिब जिग्र धम तिष्ठ मन यच्छ ऋच्छ दौसीय सीधा। तत्र किं भवति? यच्छ भवति। किं भवति? यच्छ भवति। अतः अत्र अब बोल सकते हैं क्या प्रयोग बनना चाहिए? भ्रष्ट अधिकारिणा ते धनम यच्छन्ति, ते धनम यच्छन्ति। लेकिन कौमुदी में लिखा हुआ है दास्या संयच्छति कामुकः, ऐसा लिखा हुआ है। अब वो दास्या संयच्छति को यहाँ नहीं ला करके मैंने ऐसा चिंतन किया कि भाई भ्रष्ट अधिकारी को भी तो क्या देते हैं हम? धन देते हैं। और वो भी व्यवहार कैसा है? अशिष्ट है। धातु कौन सी है? दाणी है, यच्छति इत्यादि में। क्यों नारायण, भवितुमर्हति? अस्तु। अतः अत्र एकः नियमः अस्ति। तत्र अशिष्ट व्यवहारे दान प्रयोगे चतुर्थ्यर्थे तृतीया इति भवन्तः अपि नैकानि वाक्यानि अत्र निर्मातुं शक्नुवन्ति। एतादृशानि वाक्यानि। स्पष्टं? हाँ, धन के लिए स्वामी की स्तुति करता है। बोलिए, जल्दी जल्दी बोलिए, समय नहीं है। धनाय, हाँ बोलिए। धन के लिए स्वामी की स्तुति करता है। हाँ बोलिए, बोल सकते, शीघ्रं शीघ्रं वदन्तु। हाँ, धनाय स्वामिनं स्तौति इति भवितुमर्हति, अथवा स्वामिनः स्तुतिं करोतु। साधु आत्म कल्याण के लिए वेदांत पढ़ते हैं। साधु आत्म कल्याणाय वेदांतम पठन्ति। अच्छा बताओ नारायण,
अत्र कः नियमः? चतुर्थी तु अस्ति, केन नियमेन चतुर्थी अस्ति अत्र? अस्तु, समय नास्ति अस्माकं। तादर्थे चतुर्थी वाच्या, एकं वार्तिकम् अस्ति, तादर्थे चतुर्थी वाच्या इत्युक्ते इसके लिए उसके लिए ऐसा करके वाक्य बनते हैं, ठीक है। अस्तु, भक्ति ही ज्ञानात् कल्पते, अत्र किं स्यात्? शीघ्रं शीघ्रं वदन्तु, समय नास्ति। किन्द्रपि सम्पद्यमाने च भक्ति ज्ञानाय कल्पते इति वाक्यं भवति। यह छात्रों के लिए सुखकर है। छात्रेभ्यः हितम, एकम वार्तिकम अस्ति हित योगे च, 4 वार्तिक आते हैं उस जगह पर, तो हम इसका प्रयोग कर सकते हैं। जैसे ब्राह्मणाय हितम, वैसे ही छात्रेभ्य हितम। अस्तु, विश्वरूप भगवान को वे नमस्कार करते हैं। हाँ बोलिए जल्दी। नमस्कार करते हैं। अब इसमें हम लोग बहुत समय लगाएंगे, तो क्या बोलेंगे? विश्वरूपाय भगवते नमस्कुर्वन्ति, अत्र चतुर्थी भवति। स्पष्टम? किं सूत्रम अस्ति? नमः स्वस्ति नास्ति भगिनी, अत्र किम अस्ति सूत्रम? जानाति सा जानाति? हाँ, नमस्कुर्वन्ति इत्युक्ते नमस्कुर्मः नृसिंहाय नमस्कुर्मः इति भगवन्तं विश्वरूपम् अनुकूलयितुं वयं तत्र तुतीयां प्रवाद्य चतुर्थीं कुर्मः। नमस्कुर्मः इति। अत्र एकं सूत्रम् अस्ति, क्रियार्थोपपदस्य च कर्मणि स्थानिनः अनेन सूत्रेण भगवन्तम् अनुकूलयितुम् इति तत्र भवति। यथा स्वयं भुवे नमस्करोमि, ब्रह्मा जी के लिए क्या करता हूँ? ब्रह्मा जी को अनुकूल करने के लिए नमस्कार करता हूँ। होता है कि नहीं होता है? हाँ, नमस्करोति देवान् तत्र द्वितीया अस्ति। हाँ, अत्र एकम् इत्युक्ते द्वितीयां प्रवाद्य चतुर्थी भवति। स्पष्टम्? अग्रे एतस्मिन् विषये बहु किमपि अस्ति। इदं सूत्रं यदि पश्यन्ति चेत् नियमं ज्ञास्यन्ति। हाँ, भिषजाय नमः शुद्धम् अस्ति अशुद्धम् अस्ति? सम्यक् अस्ति? हाँ, वदन्तु, भिषजाय नमः शुद्धम् अस्ति अशुद्धम् अस्ति? हाँ, नारायण भवतः अत्र वैमत्यम् अस्ति वा? अस्मिन् सूत्रे विश्वरूप भगवान को नमस्कार करते हैं। ठीक है, और क्या होना चाहिए थोड़ा बताओ। हाँ, बस वही अर्थ, उसी को बताना चाह रहे हैं बस। अस्तु, हाँ लिखा नहीं, सत्यम। अतः एव तद्वाक्यम् अस्ति तादृशं वाक्य। हाँ, भिषजाय नमः, भिषजे नमः, नमः योगे चतुर्थी भवति। भवन्तः जानन्ति, देवेभ्यो नमस्करोति, अत्र किं भविष्यति? देवान् नमस्करोति इत्युक्ते अत्र नमः अस्ति, किन्तु अग्रे किं पदम् अस्ति? क्री धातुना तत्र तिङन्त पदम् अस्ति। अतः उपपद विभक्तेः कारक विभक्तिर बलीयसी इति एकः नियमः अस्ति। अतः देवान् नमस्करोति तद्भवति। अग्रे अस्ति, संस्कृत निंदकों के लिए संस्कृत छात्र पर्याप्त है। संस्कृत निंदकेभ्यः छात्राः अलम, अलम इति पदं विहाय अन्यानि कानि पदानि भवितुमर्हन्ति? हाँ, एक तो प्रभुः, एकः समर्थः, एकः शक्तः और अन्यत् अलम। अलम इत्यस्य अर्थः भूषणमपि भवति। अलंकार इत्यस्मिन् अर्थे अपि, अलंकरोति इत्यस्मिन् अर्थे अपि अलम पदस्य अर्थाः भवन्ति, किन्तु अत्र पर्याप्त्यर्थे इदं पदम् अस्ति। अस्तु, किं सूत्रम् अस्ति? नमः स्वस्ति स्वाहा स्वधा अलम वषड् योगाच्च। भवन्तः स्वस्ति विषये जानन्ति एव, स्वधा विषये जानन्ति। एतेषां योगे का विभक्ति भवति? चतुर्थी। अलम प्रभुः समर्थः शक्तः, एतेषां स्वस्ति छात्राणां भूयात्। अत्र किं स्यात्? अत्र चतुर्थी स्यात्, छात्राणां स्थाने चतुर्थी। हाँ, तत्र किं भविष्यति? स्वस्ति छात्रेभ्यो भूयात्। अस्तु, सम्यक्। आंग्ल भाषाविद संस्कृत विद्वानों से अलग होते हैं। अत्र पृथक इति भवन्ति, एतत् भवितुमर्हति। अन्यत् वाक्यं
वदन्तु अन्यत् भवान् सम्यक् उक्तवान् अस्ति किन्तु इतोपि भवान् किम् उक्तवान् अस्ति पुनः वदतु। आङ्ग्लभाषावित् संस्कृतविद्वद्भिः न भवन्ति पञ्चमी विद्वद्भिः तु तृतीयः अस्ति, विद्वद्भ्यः भवन्ति, इतरः भवन्ति, इतरे भवन्ति, है ना। अस्तु पश्यामः अग्रे। मेरे से दूर हो या पास, वदन्तु। हाँ हाँ किमस्ति? एकं पदमस्ति आरात्, है ना। तर्हि किं पंचमी मद आरात्। आरात् इत्यस्य अर्थः दूरमपि भवति, हाँ पास में भी, ये दोनों अर्थ होते हैं, ठीक है। राष्ट्रभक्ति के बिना कोई भी देश विकसित नहीं हो सकता है। हाँ अत्र किं भविष्यति? अब बिना इत्यस्य स्थाने एकं पदमस्ति ऋते। ऋते योगे का विभक्ति भवति पंचमी भवति। अतः शीघ्रं शीघ्रं वदामि। अतः भवन्तः अवगच्छन्तु। नगर के पूर्व दिशा में मंदिर है। हाँ बोलिए, कौन बोलेंगे? भगवान वदतु महोदय। नगरस्य पूर्वस्यां दिशायां मन्दिरमस्ति। कथं भविष्यति वदतु। पूर्वस्यां दिशायां च दिशि। पूर्व इत्यस्य अर्थः एव दिशा अस्ति। पूर्वस्यां दिशायां तद्भवति, किन्तु पूर्व इति दिशा एव अस्ति। पूर्व शब्दः दिशावाची एव अस्ति। अतः दिशा इत्यस्य उल्लेखः न भवति चेदपि वरम्। तर्हि नगरात् पूर्वः मन्दिरम् अस्ति इत्युक्ते अत्र दिशावाची यत् पदम् अस्ति। अस्तु सम्यक्। हाँ अत्र अभी व्याकरण कालांश से पहले दर्शन कक्षा होती है। अत्र पूर्व शब्द एव योज्येत, किन्तु अत्र दिशावाची नास्ति, कालवाचकः शब्दः अस्ति। अतः कालवाचकात् शब्दात् अपि पूर्व शब्दात् का विभक्ति भवति? पंचमी विभक्ति भवति। प्राग् अपि प्रयोक्तुं शक्यते, किन्तु पूर्वः अपि प्रयोज्यते चेत्, यथा चैत्रात् पूर्वः फाल्गुनः, एतादृशाः प्रयोगाः शास्त्रेषु दर्शिताः सन्ति। अग्रे भारत के बाहर अनेक भारतीय निवास करते हैं। अपपरि बहिरंचवः इति एकमस्ति। अतः अत्र बहिः योगे का विभक्ति भवति? पंचमी भवति। अतः भारतात् बहिः नैके भारतीयाः निवसन्ति। एतद् अस्माभिः कर्तुं शक्यते, पठितुम् अर्हन्ति। अत्र पश्यन्तु, अन्यः, भिन्नः, इतरः, आरात्, ऋते, दिशावाचकः पूर्व शब्दः अथवा कालवाचकः पूर्व शब्दः, पूर्व पदम् और बहिः, एतेषां योगे का विभक्ति भवति? पंचमी विभक्ति भवति। स्पष्टम्? अत्र शंका नास्ति? अस्तु। सः रामस्य पृथक् अस्ति। अत्रापि अशुद्धि अस्ति, अतः सः रामात् पृथक् अस्ति इत्युक्ते और अन्यत् किं भविष्यति? धन के बिना परिवार नहीं चलता है। हाँ किं भवितुमर्हति अत्र? धनेन बिना और धनात् ऋते और देखिए एक पद है नाना। किम पदम अस्ति? नाना। नाना का अर्थ क्या है? नाना का अर्थ बिना भी होता है, बहुत भी होता है, और एक अर्थ और अमर कोश में दूसरा अर्थ दिया है अलग। नाना के अनेक अर्थ हैं। तो हम ये कर सकते हैं, धनम नाना, अना परिवारः चलितुं नारति एवं कर्तुं शक्यते। बिना प्रयत्नेन फल नहीं मिलता है। प्रयत्नं नाना फलं न लभते। अने अस्मिन् योगे अपि वयम् अत्र नियमस्ति पृथक् विना नाना। एतेषां योगे का विभक्ति? द्वितीया, तृतीया, पंचमी। अस्तु भवन्तः ज्ञातुम् अर्हन्ति। पृथक् विना नाना एतेषां योगे का विभक्ति भवति? द्वितीया विभक्ति, तृतीया विभक्ति, पंचमी विभक्ति। सूत्रमस्ति पृथक् विना नानाभिस्
तृतीया अन्यतरस्याम। अन्यतरस्याम इत्युक्ते वैकल्पिकेन वैकल्पिकं कार्यं तत्र अस्ति। विश्वविद्यालय से दूर है तो एकम अस्ति अस्माकं आंतिकम, एकम अस्ति दूरम। हाँ, गांव के समीप है तो अंतिक और दूर दो शब्द है। तो यहाँ पर दूरांतिकार्थेभ्यो द्वितीया अनंतरम तृतीया अनंतरम पंचमी विभक्ति त्रयं भवति। अतः किं भवितुमर्हति? विश्वविद्यालयस्य दूरम, विश्वविद्यालयस्य दूरेण, विश्वविद्यालयस्य दूरात् इति भवितुं शक्यते। अंतिकम, अंतिकम इत्युक्ते समीपे। अस्तु, समय नास्ति, अतः शीघ्रं शीघ्रं। अध्यापक के दक्षिण ओर विद्यार्थी पढ़ रहे हैं तो दक्षिणतः, यथा मम दक्षिणतः महोदय अस्ति, है मम वामतः, पुरतः, पृष्ठतः, भवन्तः जानन्ति एव। तत्र का विभक्ति भवति? षष्ठी विभक्ति भवति। किं सूत्रम् अस्ति? षष्ट्यत् सर्थः प्रत्यय किमस्ति? प्रत्ययेन इति एकं सूत्रमस्ति। किं सूत्रमस्ति? षष्ट्यत् सर्थः प्रत्ययेन एतत् सूत्रमस्ति। स्पष्टं? षष्ट्यत् तसर्थ प्रत्ययेन इति एकं सूत्रमस्ति। अतः तत्वयं कर्तुं शक्नुमः। मेरे सामने तुम क्या कर रहे हो? तो बोलिए मम पुरतः भवान किं करोति? हाँ हाँ, पुस्तक के ऊपर पेन रखा है, पुस्तकस्य उपरि लेखनी अस्ति। अतः पुरतः पुरस्तात् उभयता साधुत्वम् अस्ति, उपरि उपरिष्टात् उभयता साधुत्वम् अस्ति। स्पष्टं? पश्यन्तु, दक्षिणतः, पुरतः, पुरस्तात्, उपरि, उपरिष्टात् एतेषां योगे का विभक्ति भवति? षष्ठी विभक्ति भवति। केन सूत्रेण अत्र किं सूत्रं कार्यं करोति? षष्ट्यत् षष्ट्यत् प्रत्ययेन इदं सूत्रं कार्यं करोति। हाँ, परिसर से बाजार दूर है, वदन्तु। हाँ, किं भवितुमर्हति अत्र? हाँ, दूरम निकटम। किमस्ति? दूरम निकटम। एतेषां योगे पंचमी विभक्ति अथ च षष्ठी विभक्ति भवति। दूरान्तिकार्थैः षष्ट्यन्यतरस्याम्। अतः परिसरात् निकटम अथवा परिसरात् दूरम अथवा परिसरस्य निकटम अथवा परिसरस्य दूरम, अनेन प्रकारेण वयं प्रयोगान् कर्तुं शक्नुमः। अस्तु, अत्र विभक्ति द्वयं पंचमी षष्ठी। अवगम्यते प्रश्न? अस्तु, समय नास्ति, अतः अग्रे पश्यन्तु। तुल्यः, सदृशः, समः एतेषां योगे का विभक्ति भवति? तृतीया विभक्ति अथ च षष्ठी विभक्ति भवति। किं सूत्रमस्ति? तुल्यार्थैर् अतुलोपमाभ्यां तृतीया अन्यतरस्यां। हाँ, अत्र कथ्यते तुल्यः सदृशः समो वा कृष्णस्य कृष्णेन वा। अतः कृष्णस्य उपमा नास्ति, तेन सदृशः कश्चनपि नास्ति। अतः एतादृशः प्रयोगे अत्र भवन्ति। पुनः साधु असाधु प्रयोगे का विभक्ति भवति? सप्तमी विभक्ति भवति। एकं वार्तिकम् अस्ति साधु असाधु प्रयोगे च। यथा कृष्णः मातरि साधु मातुले असाधु। कोई एक किसी व्यक्ति के लिए साधु हो सकता है, किसी के लिए असाधु हो सकता है। अतः यस्य कृते सः असाधु अस्ति तस्मिन् जने इत्युक्ते तत्र सप्तमी विभक्ति भवति। यथा मातुले मातरि, सः मातरि साधु, सः मातुले असाधु। अथवा अयम् किमस्ति तत्र अध्यापके साधु अथवा अध्यापके अयम् असाधु। अनेन प्रकारेण वयं कर्तुम्, अयं विश्वविद्यालये साधु, अयं विश्वविद्यालये असाधु इत्युक्ते ये विश्वविद्यालय के लिए अच्छा पुरुष है, ये असाधु पुरुष है। ये देश के लिए खराब है, ये देश के लिए अच्छा है। तो कौन सा वार्तिक लगा देंगे? साधु असाधु प्रयोगे च। और क्या कौन सी विभक्ति कर देंगे? सप्तमी। स्पष्टम? ये चीजें हम याद रखेंगे तो काम आएगा। साधु निपुणः एतयो योगे का विभक्ति भवति? सप्तमी विभक्ति भवति। यथा अयं व्याकरणे निपुणः। अनेन प्रकारेण वयं प्रयोगान् कर्तुं शक्नुमः। समयः अधिकः नास्ति, अतः शीघ्रं शीघ्रं वयं कुर्मः। अधिक शब्द योगे का विभक्ति? पंचमी सप्तमी च विभक्ति भवता। अधिक शब्द योगे, अधिक शब्द के योग में कौन सी विभक्ति होती है?
पंचमी विभक्ति अथ च सप्तमी विभक्ति ही भवति। अनेन प्रकारेण अनेके इतोपि नैकानि वार्तिकानि सन्ति, अनेके प्रसंगाः सन्ति, तत्र वयं तान् इतोपि वयं परिशीलयितुं शक्नुमः। यथाशक्ति यावन्तः विषयाः अस्माकम् अनुवादाय अथ च अस्माकं भाषणाय अथ च संस्कृतं पठनाय यावन्तः विषयाः समपेक्षन्ते तावन्तः विषयाः अत्र अस्माभिः चर्चिताः सन्ति। मन्ये भवन्तः अनेन अनया कक्षया लाभान्विताः स्युः अथवा अभवन् इति अहं भावयामि। एवम् इत्येव उक्त्वा स्वभाषणात् विरमामि। धन्यवादाः।